पञ्चाङ्गरुद्राणाम् व्यासपूर्वकम् जपहोमार्चनाभिषेकविधिम् व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी त्वजानस्तनुवासन्तमया गिरिशन्ताभिचागसीः शिखायै नमः। अस्मिन्महत्यर्नवेऽन्तरिक्षे भवा अधि तेषागुम् सहस्रयोजने वधन्वालितन्वसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुम् सहस्रयोजने वधन्वालितन्वसि ललाटाय नमः। हगुंसुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिनुरोढसत् नृषद्वरसदृतसद्यो वसदब्जा गोजारितज अद्रिजारितम् बृहत् भ्रुवोर्मध्याय नमः। त्र्यम्बकैकजावहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीजमामृतात् नेत्राभ्याम् नमः। नमः श्रुत्याय च पच्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाव्याय च वैशन्ताय च कर्णाभ्याम् नमः। मानस्तोकेतनये मान आयुषि मानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो बधीर्घविष्मन्तो नमसा विधेमते नासिकायै नमः। अवतत्यदनस्त्वगुम् सहस्राक्षसतेषुधे निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव मुखाय नमः। नीलग्रीवाश्चिदिकण्ठाः सर्वा अधः क्षमाचराः तेषागुम् सहस्रयोजने वधन्वालितन्वसि कण्ठाय नमः। नीलग्रीवाश्चिदिकण्ठादिवगुम् रुद्रा उपसृताः तेषागुम् सहस्रयोजने वधन्वालितन्वसि उपकण्ठाय नमः। नमस्ते अस्त्वायुधायानातताय धृष्टवेः उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने बाहुभ्याम् नमः। याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मजा परिभुज उपबाहुभ्याम् नमः। पर्यो रुद्रस्य हेतिर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भस्तनुष्ववेड्भस्तोकागतनजाय मृणज मणिबन्धाभ्याम् नमः। ये तीर्थानि प्रचरन्ति श्रुकावन्तो नृषङ्गिणः तेषागुम् सहस्रयोजने वधन्वालितन्वसि हस्ताभ्याम् नमः। सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्व माम् भवोद्भवाय नमः। अङ्गुष्ठाभ्याम् नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। तर्जनीभ्याम् नमः। सद्गुरु सद्गुरु जय गुरु जय गुरु नारायणानंद गुरु मलयाళ सद्गुरु जय गुरु घोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। मध्यमाभ्याम् नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अनामिकाभ्याम् नमः। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो।
कनिष्ठिकाभ्यां नमः नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो सद्गुरु प्रभु मंगलम मंगलम मौनि शेखर मंगलम मंगलम भक्तवंद्य मंगलम मंगलम योगी पुंगवा रामानंद भारती गंगारमुना कर्पूर मंगल हारती नम आमी वत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रसकारेभ्यश्च वो नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रिकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमस्त्रिकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽस्लिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमोऽस्लिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठ सद्गुरु महाराज के सद्गुरु महाराज के सद्गुरु महाराज के सद्गुरु महाराज के व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो
नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमश्वभ्यश्वपतिभ्यश्च वो नमः भवाय च रुद्राय च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्ठमाय चेषुम